శ్రీరామనవమి సందర్భంగా సామూహిక కుంకుమ పూజలు జరుగుతున్నాయండి. ఆ వీడియో చూద్దాం. భద్రం పరశురామ నామదేశ్య కోటం ధర్మవతి पूजा सीतारामचंद्र स्वामी दिव्य అందులో దగ్గర అడ్డుపడి కానీ కొబ్బరిగా ఉంటుంది కానీ తొలగి కొట్టుకొని ఇస్తామా पुरुषोत्तमाय नमः स्मेत्तमकराय नमः पिताभाषुन्याय नमः पूर्वभाषुन्याय नमः लघुवाय नमः अनन्तगुणकविराय नमः नरोत्तकुन्दाय नमः मयामशाय नमः चारित्राय नमः महावादिपूजिताय नमः ओं सेवाकृते नमः श्रीरामाय नमः जितापरासाय नमः सर्वसेत्ताय नमः हराय नमः शृंगाय नमः सुन्दराय नमः सुरागाय नमः सीतावल्लभाय नमः पेता वासवे नमः दुर्जनाय नमः ओं सर्वयज्ञदायकाय नमः यज्ञे नमः श्रीरामरणवज्जिताय नमः शिवलिङ्गप्रतिष्ठात्राय नमः सर्वसगुणसुरजिताय नमः परमात्मने नमः परास्मरे ब्रह्मण्ये नमः नमः श्रीकृष्णवल्लभे नमः बुद्धनन्दाय नमः नित्याय नमः शाश्वताय नमः सदापदाय नमः परामाय नमः अक्षराय नमः अच्युताय नमः केवलाय नमः अनन्ताय नमः समात्मने नमः परमात्मिकाय नमः जानित्याय नमः वेदनन्दाय नमः रक्षसन्तवन्धिताय नमः ओं निरञ्जनाय नमः निरञ्जलिङ्गाय नमः वेदनाय नमः लक्ष्मणन्दाय नमः रावणकन्याय नमः रम्याय नमः जागृतेवयाय नमः जागृते नमः ओं सर्वविद्याय नमः महाविद्याय नमः ओं सुखापूर्णाय नमः शोभाय नमः वंशकर्याय नमः वीराय नमः मौलिकाय नमः परमेश्वराय नमः त्रिगोलसुन्दराय नमः ज्ञानसुन्दराय नमः कामचन्द्राय नमः गुरुवाय नमः स्वरूपाय नमः भीमाय नमः मोक्षप्रदाय नमः भक्तरीशन्याय नमः भाव्याय नमः भवान्याय नमः भाविचित्याय नमः श्रीमूर्ते नमः अमृताश्रयाय नमः निराश्रयाय नमः निरालाय नमः निराकृतधोर्भय नमः श्रीफल्याय नमः श्रीमात्रे नमः श्रीसाये नमः साये नमः श्रीनिवासाय नमः प्रियाय नमः कर्ते नमः भक्तलोकभागवाय नमः श्रीधराय नमः ईश्वरन्याय नमः परावेदरूपाय नमः सदानन्दे नमः सदानन्दे नमः भक्ताभिरामाय नमः प्रियावल्लभाय नमः नानाविधपरिमलपत्रपुत्रपूजां समर्पयामि हिरण्यवर्णां सुवर्णरजितां चन्द्रां हिरण्मये ओम शारंज्ञान महाभोगंगाय महाभोगज्ञान महाभोगंगाय महाभोगंगाय महाभोलिंगाय महासुंजाय महासोमलिंगाय महा अक्षत्वे नमः सरे सौभाग्य रुद्राय बलो जस्ताय रुद्राय बलो जस्ताय बलो गलगताय रुद्राय बलो जस्ताय रुद्राय गामोनि बाहुज्ञान महा भगवान जय नमः
ओम श्री भाव्याय नमः शिवन्याय नमः रुद्रांगाय नमः मधुवे नमः कालिकाय नमः कालिकाय नमः दुर्गाय नमः महालक्ष्मी नमः महामाय नमः परापाय नमः रंभाय नमः अंबिकाय नमः ग्राम्य नमः वसुदेवाय नमः जगन्माताय नमः जगन्नाथाय नमः सर्वाय नमः सर्वांगाय नमः सर्वाय नमः सर्वरूपाय नमः सर्वास्तिकाय नमः सर्वास्तिकाय नमः विरोचाय नमः सानिध्याय नमः क्लय नमः दुर्गाय नमः विशाय नमः महिषासुरमर्दनाय नमः समर्पयाय नमः लांजिराय नमः कामाय नमः शंभराय नमः शंभवाय नमः सत्सराय नमः सर्वमंगलाय नमः लावण्याय नमः सौंदर्याय नमः सर्वात्मने नमः गायत्र्यै नमः गांधर्वाय नमः जय नमः जय नमः अंजिताप्रियाय नमः अंजिताय नमः अंजिताप्रियाय नमः పెట్టాను. ఈ విధంగా సామూహికంగా వ్రతాలని ఈ మధ్యకాలంలో అన్ని గ్రామాలలోని గ్రామ పెద్దలు కావచ్చు, లేదా ఆ కాన్స్టిట్యున్సీలో ఉన్న రాజకీయ నాయకులు కావచ్చు, ఎవరో ఒకరు గుళ్ళకి ఈ విధంగా స్పాన్సర్ చేస్తున్నారు. ఈ కుంకుమ పూజకు కావాల్సిన అంత సామాగ్రిని మొత్తం వారే ఇస్తారు. కేవలం స్త్రీలు దీనిలో పాల్గొంటారు. देह में सीताराम परब्रह्म सीतावल्लभ कुंकुमार्चना पूजा समये परिसमाप्ति पूजा करिष्ये।